अथ सप्तमोऽध्यायः शौनक उवाच निर्गते नारदे सूत भगवान् वादरायणः सूतवांस्तद विप्रेतं ततः कीमाकरोद् विभुः सूत उवाच ब्रह्मनद्यां सरस्वत्यामाश्रमः पश्चिमे तटे शमाप्रास इति प्रोक्त ऋषिणां सत्रवर्धनः तस्मिन् श्व आश्रमे व्यासो वदरीखण्डमण्डिते आसीनोप्य उपस्पृश्य प्रणिदद्धौ मनः स्वयं भक्तियोगेन मनसि सम्यक् प्रणीहिते मले अपश्यत् पुरुषं पूर्वं मायां च तदपाश्रयां यया सम्मोहितो जीव आत्मानं त्रिगुणात्मकं परोऽपि मनुतेनर्थं तत्कृतं चाभिपद्यते अनर्थोपशमं साक्षात् भक्तियोगमधोक्षजे लोकस्या जानतो विद्वांस चक्रे सात्वत संहितां यस्यां वै श्रूयमाणायां कृष्णे परमपूरुषे भक्ति रुत्पद्यते पुंसः शोका मोह भयापः स संहितां भागवतीं कृत्वा नुक्रम्य चात्मजां शुकमध्यापयामास निवृत्ति निरतं मुनिः शौनक उवाच स वै निवृत्ति निरतः सर्वत्रोपेक्षकौ मुनिः कस्य वा बृहितो मेता मात्मा रामः समाभ्यसत् शूत उवाच आत्मा रामश्च मुनयो निर्गन्था अप्युरुक्रमे कुर्वन्त्या हेतुकीं भक्ति मिथ्युं भूतगुणौ हरिः हरेर्गुणाक्षिप्तमतिर्भगवान् वादरायणिः अध्यगान् महदाख्यानां नित्यं विष्णुजनप्रियः परीक्षितोत्थः राजर्षे जन्म कम विलापनं संस्थां च पाण्डुपुत्राणां वक्षे कृष्ण कथोदयं यदा मृधे कौरवसिञ्जयाणां विदेशथो वीरगतिं गतेषु भृकोदराविद्धगदाभिभीर्मस भग्नो रुदण्डे धृतराष्ट्रपुत्रे भर्तुः प्रियं द्रौणीरिति स्म पश्यन् कृष्णासुतानां स्वपतां शिरांसि उपाहरद्विप्रियमेव तस्य जुगुप्सितं कर्म विगर्हयन्ति माता शिशूनां निधूनां सुतानां निशम्य घोरां परितप्यमाना तदा रुद्बाष्पकुलाकुलाक्षी त्वां सान्त्वयान्माह किरीटमाली तदा शुचस्ते प्रमिजामि भद्रे यद्ब्रह्मबन्धुः शिर आततायिनः गाण्डीव मुक्ते विशिखैरुपाहरे त्वाक्रम्य यत्स्ना ससिदग्धपुत्रा इति प्रियां वल्गुविचित्रजल्पिः ससात्वयित्वाच्युतमित्रसूतः अन्वाद्रवद्दंसित उग्रधन्वा कपिध्वजो गुरुपुत्रं रथेण तमापतस्त्वं सविलक्ष्य दूरात् कुमारहोद्विग्नमनारथेन पराद्रवत्प्राणपरिप्सुरुर्वाङ् यावद्गमं रुद्रभयायथार्कः यदा शरणमात्माना मैक्षत श्रान्तवाजिनम् अन्तरं ब्रह्म शिरोमेने आत्मत्राणां द्विजात्मजः अथोपस्पृश्य सलिलं सन्दधे तत्समाहितः अजानन्नुपसंहारं प्राणकृच्छ उपस्थिते ततः प्रादुष्कृतं तेजः प्रचण्डं सर्वतो दिशं प्राणपदमभिप्रेक्ष्य विष्णुं जिष्णुरुवाचः अर्जुन उवाच कृष्ण कृष्ण महाबाहो भक्तानामाभयङ्कर त्वमेको दज्यमानानामपवर्गोऽसि संसृते त्वमाद्यः पुरुषः साक्षादीश्वरः प्रकृतिः परः मायां बुधस्य चिच्छक्त्य कैवल्यस्थित आत्मनि स एव जीवलोकस्य मायामोहितचेतसः बीधत्से स्वेन वीर्येण श्रेयो धर्मादिलक्षणं तथायं चावतारस्ते भुवो भारजिहीर्षया स्वानां चानन्यभावाना मनुध्यानाय चासकृत् किमीदं श्वितकुतो वेति देवदेव न वेद्म्यहम् सर्वतो मुखमायाति तेजः परमदारुणं श्रीभगवानुवाच
वेथेदं द्रोणपुत्रस्य ब्राह्ममन्त्रं प्रदर्शितं नैवाशौ वेदसंहारं प्राणावाध उपस्थिते न ज्यास्यान्यतमं किञ्चि दस्त्रं प्रत्यवकर्षणं जज्यस्त्रतेज उन्मद्ध मस्त्रज्ञो ज्यस्त्रतेजसा। सूत उवाच श्रुत्वा भगवता प्रोक्तं फाल्गुनः परिवीरः स्पृष्ट्वा पस्तं परिक्रम्य ब्राह्मं ब्राह्माय संदधे संहत्यान्यो न मूभायोस्तेजसी सरसंभृते आवृत्यो रोदसीखं च बभ्रीधातेर्कवन्निवत् दिष्टास्त्र तेजस्ततयोस्त्रिल लोकान् प्रद्यन्म्य महत् दज्यमानः प्रजाः सर्वः संवर्तकमंसत प्रजोपप्लवमालक्ष्य लोकव्यतिकरं च तं मतं च वासुदेवस्य संजहारार्जुनोद्वयं तत आसाद्य तरसा दारुणं गौतमीसुतं बबन्धामर्षतास्माक्षः पशुं रशनया यथा शिबिराय निनिसन्तं दाम्ना बद्ध्वा रिपुं वलात् प्राहार्जुनं प्रकुपितौ भगवानं बुजेक्षणम् मैनं पार्थावसी त्रातुं ब्रह्मबन्धुमिमं जहि योसा वनागसः सुप्ता नवधिन्नी शिवालकान् मत्तं प्रमत्तमुन्मत्तं सुप्तं बालं स्त्रियं जडं प्रपन्नं विरथं भीतं नारिपुं हन्ति धर्मवृत् स्वप्राणान् यः परप्राणिः प्रपुष्णात्य घृणं खलः तद्धदस्तस्य हि श्रेयो यद्दोसात् याथ्यदः पुमान् प्रतिश्रुतं च भवता पाञ्चाल्यै शृण्वतो मम आहरिष्य शिरस्तस्य यस्ते मानीनि पुत्रः तदश्यो वधतां पाप आततायत्मबन्धुः भर्तुश्च विप्रयं वीर कृतवान् कुलपांसनः एवं परीक्षता धर्मं पार्थः कृष्णेन चोदितः नेच्छद्धन्तं गुरुसुतं यद्यप्यात्माहनं महान् अथोपेत्य स्वशिबिरं गोविन्दप्रियसारथिः न वेद्यायत्तप्रियायै शोचन्त्या आत्मजानहतान् तथा हृतं पूषवत्पाशबद्ध मबाङ्मुखं कर्म जुगुप्सितेन निरीक्ष्य कृष्णा प्रकृतं गुरोः सुतहं वाम स्वभावा कृपया ननाम च उवाच च संतस्य बन्धनानायनं सति मुच्यतां मुच्यतामेष ब्राह्मणो नितरां गुरुः सरहस्यो धनुर्वेदः सविसर्गोपसंयमः अस्त्रग्रामश्च भवता शिक्षितो यदनुग्रहात् स एष भगवान् द्रोणः प्रजारूपेण वर्तते तस्यात्मनोर्धं पत्न्यास्ते नान्वगाद् वीरसूकुपि तद्धर्मज्ञ महाभाग भवद्भिर्गौरवं कुलं वृजिनं नार्हति प्राप्तुं पूज्यं वन्द्यामभीक्ष्णसः मारोदीदस्य जननी गौतमी पतिदेवता यथाहं मृतवत्स्यार्ता रोदी मश्रुमुहुर्मुहु यहि कोपितं ब्रह्मकूलं राजानैरजितात्मभिः तत्कूलं प्रदहत्याशु सानुबन्धं सुचार्पितं शूत उवाच धर्म्यां नायं सकुरणं निर्वलीकं समं महत् राजा धर्मसुतो राज्ञः प्रत्यनन्दद्वचो द्विजः नकुलः सहदेवस्य ययुधानो धनञ्जयः भगवान् देवकी पुत्रो ये चान्य यास्य योषितः त्रत्राहामर्षितो भीमस्तस्य श्रेयान् वदः स्मृतः न भर्तुनात्मनश्चार्थे यो यान् सुप्तान् शिशून् वृथा निशम्य भीमगदितं द्रौप्यद्यश्च चतुर्भुजः आलोक्य वदनं सख्यु हृदमाह हसन्निव श्रीकृष्ण उवाच ब्रह्मबन्धुर्न हन्तव्य आततायैवधार्हणः मयैवोभाय मां नातं परिपाह्यनुशासनं कुरु प्रतिश्रुतं सत्यं यत्यत्शान्तायता प्रियां प्रियं च भीमसेनस्य पाञ्चाल्यमध्यमेव च। सूत उवाच अर्जुनः सहसाज्ञाय हरेर्हादर्थमासिना
सूत उवाच अर्जुनः सह संज्ञाय हरेर्हार दमथासिना मणिं जहार मूर्धन्यं द्विजस्य सह मूर्धजं विमुच्य रसनाद्बद्धं बालहत्याहत प्रभं तेजसामणिनाहीनं शिबिरान्नी रयापयत् वपनं द्रविणादानं स्थानानिर्यापणं तथा एष हि ब्रह्मबन्धूनां वधो नान्योऽस्ति दैहिकः पुत्रशोकातुरः सर्वे पाण्डवः सह कृष्णया श्वानां मृतानां यत्कृत्यं चक्रुर्निर्हरणादिकम् इति श्रीमद्भागवते श्रीमहापुराणे परमहंस्यां संहितायां प्रथमस्कन्धे द्रोणीनिग्रहो नाम सप्तमोऽध्यायः।